ॐ श्रीकृष्णपरब्रह्मणे नमः। ॐ श्रीकृष्णपरब्रह्मणे नमः। श्रीमद्भगवद्गीता। श्रीमद्भगवद्गीता त्रयोदशोऽध्यायः। त्रयोदशोऽध्यायः। क्षेत्रक्षेत्रज्ञविभागयोगः। क्षेत्रक्षेत्रज्ञविभागयोगः। श्रीभगवानुवाच। श्रीभगवानुवाच। समं सर्वेषु भूतेषु। समं सर्वेषु भूतेषु। तिष्ठन्तं परमेश्वरम्। तिष्ठन्तं परमेश्वरम्। विनश्यत्स्व विनश्यन्तम्। विनश्यत्स्व विनश्यन्तम्। यः पश्यति स पश्यति। यः पश्यति स पश्यति। समं सर्वेषु भूतेषु तिष्ठन्तं परमेश्वरम्। समं सर्वेषु भूतेषु तिष्ठन्तं परमेश्वरम्। विनश्यत्स्व विनश्यन्तं यः पश्यति स पश्यति। विनश्यत्स्व विनश्यन्तं यः पश्यति स पश्यति। समं सर्वेषु भूतेषु तिष्ठन्तं परमेश्वरम्। विनश्यत्स्व विनश्यन्तं यः पश्यति स पश्यति। समं सर्वेषु भूतेषु तिष्ठन्तं परमेश्वरम्। विनश्यत्स्व विनश्यन्तं यः पश्यति स पश्यति। समं पश्यन् हि सर्वत्र। समं पश्यन् हि सर्वत्र। समवस्थितमीश्वरम्। समवस्थितमीश्वरम्। न हि नस्त्यात्मनात्मानम्। न हि नस्त्यात्मनात्मानम्। ततो याति परां गतिम्। ततो याति परां गतिम्। समं पश्यन् हि सर्वत्र समवस्थितमीश्वरम्। समं पश्यन् हि सर्वत्र समवस्थितमीश्वरम्। न हि नस्त्यात्मनात्मानं ततो याति परां गतिम्। न हि नस्त्यात्मनात्मानं ततो याति परां गतिम्। समं पश्यन् हि सर्वत्र समवस्थितमीश्वरम्। न हि नस्त्यात्मनात्मानं ततो याति परां गतिम्। समं पश्यन् हि सर्वत्र समवस्थितमीश्वरम्। न हि नस्त्यात्मनात्मानं ततो याति परां गतिम्। प्रकृत्यैव च कर्माणि। प्रकृत्यैव च कर्माणि। क्रियमाणानि सर्वशः। क्रियमाणानि सर्वशः। यः पश्यति तथात्मानम्। यः पश्यति तथात्मानम्। अकर्तारं स पश्यति। अकर्तारं स पश्यति। प्रकृत्यैव च कर्माणि क्रियमाणानि सर्वशः। प्रकृत्यैव च कर्माणि क्रियमाणानि सर्वशः। यः पश्यति तथात्मानमकर्तारं स पश्यति। यः पश्यति तथात्मानमकर्तारं स पश्यति। प्रकृत्यैव च कर्माणि क्रियमाणानि सर्वशः। यः पश्यति तथात्मानमकर्तारं स पश्यति। प्रकृत्यैव च कर्माणि क्रियमाणानि सर्वशः। यः पश्यति तथात्मानमकर्तारं स पश्यति। यदा भूतपृथग्भावम्। यदा भूतपृथग्भावम्। एकस्थमनुपश्यति। एकस्थमनुपश्यति। तत एव च विस्तारम्। तत एव च विस्तारम् ब्रह्म सम्पद्यते तदा। ब्रह्म सम्पद्यते तदा। यदा भूतपृथग्भावमेकस्थमनुपश्यति। यदा भूतपृथग्भावमेकस्थमनुपश्यति। तत एव च विस्तारं ब्रह्म सम्पद्यते तदा। तत एव च विस्तारं ब्रह्म सम्पद्यते तदा। यदा भूतपृथग्भावमेकस्थमनुपश्यति। तत एव च विस्तारं ब्रह्म सम्पद्यते तदा। यदा भूतपृथग्भावमेकस्थमनुपश्यति। तत एव च विस्तारं ब्रह्म सम्पद्यते तदा। अनादित्वान् निर्गुणत्वात्। अनादित्वान् निर्गुणत्वात्। परमात्मायमव्ययः। परमात्मायमव्ययः। शरीरस्थोऽपि कौन्तेय। शरीरस्थोऽपि कौन्तेय। न करोति न लिप्यते। न करोति न लिप्यते। अनादित्वान् निर्गुणत्वात् परमात्मायमव्ययः। अनादित्वान् निर्गुणत्वात् परमात्मायमव्ययः। शरीरस्थोऽपि कौन्तेय न करोति न लिप्यते। शरीरस्थोऽपि कौन्तेय न करोति न लिप्यते। अनादित्वान् निर्गुणत्वात् परमात्मायमव्ययः। शरीरस्थोऽपि कौन्तेय न करोति न लिप्यते। अनादित्वान् निर्गुणत्वात् परमात्मायमव्ययः। शरीरस्थोऽपि कौन्तेय न करोति न लिप्यते। हरिः ॐ तत्सत्। हरिः ॐ तत्सत्।